रणक्षुद्रघण्टानिनादाभिरामम् चलद्दाण्डवोद्दण्डवत्पद्मतालम् लसद्दुन्दिलाङ्गोपरिव्यालहारम् गणाधीशमीशानसूनुं तमीडे गणाधीशमीशानसूनुं तमीडे ध्वनिध्वंसवीणालयोल्लासिवक्त्रम् स्फुरच्छण्डदण्डोल्लसद्बीजपूरम् गलद्दर्भसौगन्ध्यलोलालिमालम् गणाधीशमीशानसूनुं तमीडे गणाधीशमीशानसूनुं तमीडे प्रकाशज्जपारक्तरत्नप्रसूनम् प्रवालप्रभातारुणज्योतिरेकम् प्रलम्बोदरम् वक्रतुण्डैकदन्तम् गणाधीशमीशानसूनुं तमीडे गणाधीशमीशानसूनुं तमीडे विचित्रस्फुरद्रत्नमाला किरीटम् किरीटोल्लसच्चन्द्ररेखा विभूषम् विभूषैकभूषम् भवध्वंसहेतम् गणाधीशमीशानसूनुं तमीडे गणाधीशमीशानसूनुं तमीडे उदच्चञ्च भुजावल्लरी दृश्यमूलो छलद्भ्रूलता विभ्रमभ्राजदक्षम् मरुत्सुन्दरी चामरैः सेव्यमानम् गणाधीशमीशानसूनुं तमीडे गणाधीशमीशानसूनुं तमीडे स्फुरन्निष्ठुरालोलपिङ्गाक्षितारम् कृपाकोमलोदारलीलावतारम् कलाबिन्दुगं गीयते योगिवर्यै गणाधीशमीशानसूनुं तमीडे गणाधीशमीशानसूनुं तमीडे यमेकाक्षरं निर्मलं निर्विकल्पम् गुणातीतमानन्दमाकारशून्यम् परं परमोङ्कारमान्मायगर्भम् वदन्ति प्रगल्भपुराणं तमीडे वदन्ति प्रगल्भपुराणं तमीडे चिदानन्दसान्द्राय शान्ताय तुभ्यं नमो विश्वकर्त्रे च हर्त्रे च तुभ्यम् नमो नन्दलीलाय कैवल्यभासे नमो विश्वबीजप्रसीदेशसूनो नमो विश्वबीजप्रसीदेशसूनो इमं सुस्तवं प्रातरुत्थाय भक्त्या पठेद्यस्तु मर्त्यो लभेत् सर्वकामान् गणेशप्रसादेन सिद्ध्यन्ति वाचो गणेशे विभो दुर्लभं किं प्रसन्ने गणेशे विभो दुर्लभं किं प्रसन्ने इति श्री गणेशभुजङ्गस्तोत्रम् सम्पूर्णम्। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। सर्वेषां जनानां सहकुटुम्बानां क्षेमस्थैर्यवीर्यविजयायुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थम् समस्तकार्याणि निर्विघ्नेन परिसमाप्त्यर्थम् यदाशक्ति महागणपति अष्टोत्तरशतनामार्चनम् अद्य करिष्ये। ध्यानम् सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः
लम्बोदरश्च विकटो विघ्नराजो विनायकः धूमकेतुर्गणाध्यक्ष पालचन्द्रो गजाननः वक्रतुण्डः शूर्पकर्णो हेरम्बः स्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। ॐ गजाननाय नमः। ॐ गणाध्यक्षाय नमः। ॐ विघ्नराजाय नमः। ॐ विनायकाय नमः। ॐ द्वैमातुराय नमः। ॐ सुमुखाय नमः। ॐ प्रमुखाय नमः। ॐ सन्मुखाय नमः।